प्रथमपादे तृतीयमधिकरणमस्ति अनिष्टाधिकारी अधिकरणम् इति। तत्रत्याः केचन विचाराः अत्र उपस्थाप्यन्ते। पूर्वतन अधिकरणेन अस्य अधिकरणस्य संगतिः अस्ति आक्षेपसंगतिः। पूर्वं सिद्धान्तः किञ्चित् उक्तः पूर्वतन अधिकरणे, स च सिद्धान्तः इत्थम्: इष्टपूर्तादीनि कर्माणि ये आचरन्ति ते इष्टाधिकारिणः, तेषां चन्द्रमो गमनमस्ति। नाम तेषां तत्र कश्चन विलक्षणः भोगः अस्ति, सुखमस्ति इत्यतः इष्टाधिकारिणः चन्द्रमसं गच्छन्ति। अत्र पुनः आक्षेपः भवति सुखविशेषः इति वक्तव्यं। वस्तुतः चन्द्रं गच्छन्ति वा इति मया इतः परिशील्यते। गतसत्रे भवति स्म चेत् पुनः पुनः प्रष्टव्यं भवति स्म। तदेव अधिकचर्चा करणीया, तत्सर्वं तत्र भवति धर्मसंस्था। किञ्चित् अन्वेषणमपि करोति, इतः परं समयः अस्ति खलु। चन्द्रलोकः इत्यनेन किं विवक्षितम्? तस्मिन् दिने चर्चा आसीत् खलु, 14 लोकेषु एव क्वचित् तस्य अन्तर्भावः स्वर्गलोके। पुनः तत्र अवान्तरप्रभेदः अपि भवितुमर्हति। कर्मणा पितृलोकः, विद्यया देवलोकः इत्यस्ति। अतः तत्र तयोः लोकयोः भेदः वक्तव्यः। कुत्रचित् पठितं सम्यक् नास्ति, परन्तु येन मार्गेण बहिर्गच्छति देहात् तस्मात् कस्मिन् लोके गच्छति इति उच्यते इति किमपि अस्ति। तदेव मार्गः अपि भिन्नः भवितुमर्हति, लोकाः अपि भिन्नाः सन्ति। अर्चिरादिमार्गः, धूमादिमार्गः, अर्चिरादिमार्गः इति तत्र द्वैविध्यम् उच्यते। तस्यैव नामान्तरं भवति। वेदान्ते चन्द्रलोकपदप्रयोगः आधिक्येन अस्ति। अत्रापि अस्ति इति वदति। कुत्र? भागवते। भागवते इति एतद् वैविध्यम् उक्तं खलु, अर्चिरादिमार्गः धूमादिमार्गः इति। गीताभाष्येपि उक्तं। किम् उत्तरायणं दक्षिणायनम् इति विवरणमस्ति खलु भगवद्गीतायां। तद्व्याख्यानावसरे एतदेव उक्तं भाष्यकारः। अर्चिरादिमार्गः, धूमादिमार्गः। तस्य पुनः नामान्तरं भवितुमर्हति। सूर्यमार्ग, चन्द्रमार्ग तदेव नामान्तराणि भवन्ति। तत्र पुनः आक्षेपः क्रियते अस्मिन् अधिकरणे। स च आक्षेपः अनिष्टाधिकारिणोऽपि चन्द्रमसं गच्छन्ति इति। तथा च कौशीतकी श्रुतिः ये वै के च अस्मान् लोकात् प्रयन्ते चन्द्रमसमेव ते गच्छन्ति इति। तया श्रुत्या सर्वेषामपि इष्टानिष्टादिकारिणां सर्वेषामपि चन्द्रमसं गमनम् उच्यमानम् अस्ति। अतः इष्टादीनाम् आचरणे सति वा अनाचरणे सति वा चन्द्रमसमेव ते गच्छन्ति इति पूर्वपक्षः। तत्र प्रश्नः भवति, कथम् उभयोरपि समाना गतिः स्वीक्रियते? इष्टादिकारिणः यदि किञ्चित् कुर्वन्ति, पुण्यं प्राप्नुवन्ति, तर्हि तेषां काचित् भिन्ना गतिः भवेत्, अनिष्टाधिकारिणां भिन्ना गतिः भवेत्। अत्र समाना गतिः इति कथम् उच्यते इति चेत् तत्र उच्यते चन्द्रमसमेव गच्छन्ति सर्वेपि। चन्द्रमसि भोगः अस्ति इष्टाधिकारिणां, भोगः नास्ति अनिष्टाधिकारिणां, तावानेव भेदः अङ्गीक्रियते इति। भोगान् पश्यन्ति न उपभुङ्क्ते। हा, एवं तथा वक्तुं शक्यते। किमपि स्वीक्रियते, इतोपि दुःखं खलु। गत्वा आगच्छन्ति तावदेव दुःखाय दृष्ट्वा प्रवासः। एवं जेलस् भवन्ति। भोगस्य ज्ञानं यावत् नास्ति चेत् तावत्पर्यन्तं दुःखं नास्ति। यदा ज्ञानम् एतादृशः भोगः सुखमस्ति तन्न लभ्यते चेत् अधिकं दुःखं। इति पूर्वपक्षो वा? इति पूर्वपक्षः। अतः एवं व्याघातः श्रूयते। केचन वदन्तः सन्ति इष्टाधिकारिणः चन्द्रमसं गच्छन्ति, अपरे वदन्ति अनिष्टाधिकारिणोऽपि चन्द्रमसं गच्छन्ति।
तर्हि तत्र का कथा इति संशयः भवति। तस्य पूर्वपक्ष उत्तरपक्षत्वेन इदानीं चर्चा प्रचलति। तथा च उच्यते चन्द्रमो गमनं यदस्ति तत् न निष्प्रयोजनं नापि प्रत्यवरोहणमात्र प्रयोजनं। चन्द्रमसं गच्छन्ति ये ते तत्र निष्प्रयोजनं न गच्छन्ति, अस्तु प्रत्यवरोहणमेव तस्य प्रयोजनं भवतु इति चेत् तथापि न भवति। दृष्टान्तः दत्तः, यथा वृक्षारोहणं न निष्प्रयोजनं नापि पतनमात्रप्रयोजनं तथा। वृक्षं यदि कश्चन आरोहति तर्हि न निष्प्रयोजनम् आरोहति, नाम यः समीचीनं ज्ञानी अस्ति सः न निष्प्रयोजनम् आरोहति नापि पतनप्रयोजनेन आरोहति इत्यतः तत्र यथा किञ्चित् अपरं प्रयोजनं लभ्यते, फलादिकं फलाहरणादिकं, तथैव अत्रापि किञ्चित् प्रयोजनम् अस्ति एव। ननु तर्हि तादृशं प्रयोजनं केवलम् इष्टादिकारिणाम् अस्ति, अनिष्टादिकारिणां नास्ति इति उच्यते। तर्हि अनिष्टादिकारिणां का गतिः इति प्रश्ने सति उच्यते यामी यातनाः अनुभवन्ति इमे अनिष्टादिकारिणः यमादयः। तत्र च श्रुतिप्रमाणं न साम्परायः प्रतिभाति बालं प्रमाद्यन्तं वित्तमोहेन मूढम् अयं लोको नास्ति पर इति मानि पुनः पुनर्वशमापद्यते मे इति। इतोपि एका श्रुतिः उच्यते वैवस्वतं सङ्गमनं जनानां यमं राजानं हविषारुवस्य इत्यादि। तर्हि इदानीं सिद्धान्तः प्रसक्ति वा? सिद्धान्ते उत्तरं दीमः। न इदानीम् उक्तं यमलोके यातनां प्राप्नुवन्ति खलु, यमालये गतवन्तः चन्द्रमसि न गतवन्तः, न गच्छन्ति इत्येव, न गच्छन्ति इति सिद्धान्तः। सिद्धान्ते इदानीम् उच्यते ये अनिष्टादिकारिणः तेषां चन्द्रलोकगमनं नैव अस्ति। यमलोकगमनम् इति वा? चन्द्रलोकगमनं नास्ति, तर्हि तेषां का गतिः इति प्रश्ने कुत्र गमनम् इति प्रश्ने सति का गतिः इत्यनेन कुत्र गमनम् इत्येव इति चेत् यमालयं गत्वा यानि यातनाः अनुभूयन्ते तैः इति। तथा च तत्र पुनः स्मृतिप्रमाणमपि मन्वादिभिः किञ्चित् उक्तं श्रूयते, तैः अपि अनिष्टादिकारिणाम् अथवा पापिनां नरकादिगमनं विहितम् अस्ति, उक्तमस्ति। किञ्च 7 नरकाः श्रूयन्ते, 7 वा 21 वा नरकाः श्रूयन्ते इति। तर्हि यदि सर्वेपि अत्रैव गच्छन्ति, नरके को वा गच्छेत्, नरकं को वा गच्छेत् इत्यतः अनिष्टादिकारिणां नरकगमनमस्ति इति तत्र सिद्ध्यति। तत्र पुनः प्रश्नः भवति, यदि सर्वेपि अनिष्टादिकारिणः इष्टादिकारिणः चन्द्रमसं गच्छन्ति, अनिष्टादिकारिणः नरकं गच्छन्ति, यामि यातनाः अनुभवन्ति इति। तत्र अनिष्टादिकारिणः इत्यस्य कोऽर्थः? न इष्टादिकारिणः इति वा अथवा निषिद्धकर्माचरणं कृतवन्तः इति वा? अर्थद्वयमपि स्वीकर्तुं शक्यते इति भाति। अर्थद्वयमपि स्वीकर्तुं शक्यते वा? प्रथमार्थे प्रथमं ये पापिनः सन्ति, द्वितीय अर्थानुसारं तु भवति। प्रथमार्थः चेत् ब्रह्मज्ञानिषु अपि तत्र तु कर्मलेपः नास्ति। परन्तु इदानीम् उक्तरीत्या विहितं कर्म न कृतवन्तः के इत्युक्ते आत्मज्ञाने भवति। विहितं कर्म न कृतम् इत्यतः तेषां पापं वा पुण्यं वा नास्ति। अतैव वदामि, अतैव तेषाम् अत्र ग्रहणं न कर्तव्यं। पापं पुण्यं किमपि नास्ति, अतः तेषां नरकप्राप्तिरपि नास्ति खलु। अतः अनिष्टादिकारिणः इत्यनेन किं निषिद्धकर्म। तत्र पुनः प्रश्नः भवति, विद्या कर्म इति मार्गद्वयम् उक्तमस्ति, कर्मणा पितृलोकः विद्यया देवलोकः इति श्रूयते। तर्हि तद् मार्गद्वयमेव उक्तम्। एतेषाम् अनिष्टादिकारिणां भवद्भिः यामि यातनाः यमालयं गच्छन्ति इति उच्यमानमस्ति, सः मार्गः उच्यते। तर्हि अस्य का कथा? कर्मणा पितृलोकः विद्यया देवलोकः इति यदुक्तं तस्य का कथा इति चेत् तृतीयः पन्थापि कश्चन उक्तः। विद्यया देवलोकं गच्छन्ति, कर्मणा पितृलोकं गच्छन्ति, ये उभयमपि नानुसरन्ति तेषां तृतीयः पन्थाः
कः पन्थाः इति चेत् श्रुतिप्रमाणं तत्र एतयोः पथोर्न कतरेण च न तानि इमानि असकृदावर्तीनि क्षुद्राणि भूतानि भवन्ति जायस्व म्रियस्व इत्येतत् तृतीयः पन्था तेनासौ लोको न सम्पूर्यते इति छान्दोग्ये। तथा च प्रश्नः अयमासीत् तत्र श्वेतकेतुः स्वस्य नाम आरुणिः श्वेतकेतुं पृच्छति अपि भवान् जानाति कथमत्र लोकः न सम्पूर्यते, अयं लोकः सम्पूर्णः कथं न भवति, पूर्णं कथं न भवति इति। भूलोकः सम्पूर्णः इत्युक्ते नाम हौस्फुल् कुतः न सम्पूर्यते इति। तर्हि न ज्ञायते इति यदा श्वेतकेतुः वदति सः आरुणिः तम् उपदिशति। केचन विद्यया देवलोकं प्राप्नुवन्ति, केचन कर्मणा पितृलोकं प्राप्नुवन्ति, ययोः उभावपि मार्गौ न स्तः तेषां जायस्व म्रियस्व इत्येतत् तृतीयः पन्थः। ते झटिति जननं प्राप्नुवन्ति, झटिति मरणं प्राप्नुवन्ति, तावानेव तेषां झटिति जननं प्राप्नुवन्ति इति वा? झटिति नाम कुत्रापि अगत्वा जननं प्राप्नुवन्ति, मरणं प्राप्नुवन्ति तावदेव। इत्युक्ते अत्र शरीरं परित्यज्य पुनः झटिति अत्रैव शरीरान्तरं प्राप्नुवन्ति इति वा? एवं वक्तुं शक्यते वा? एवं तु न वक्तुं शक्यते। एवमस्ति वा तत्र? सूक्ष्मशरीरं मुच्यते, स्थूलशरीरं झटिति तत्र शरीरान्तरं गृह्णाति। न झटिति इति नाम अग्रिमक्षणे इति न, किन्तु झटिति इत्यस्य अन्यस्मिन् लोके नास्ति इति अर्थः। लोकान्तरगमनं विनैव अपरं शरीरं प्राप्नुवन्ति इति अस्ति। परन्तु पुण्यराशे भोगः स्वर्गे, पापराशे भोगः नरके कृत्वा खलु सः भूलोके। तादृशः पुण्यराशेः भोगः नास्ति इत्यतः एव इदं। यदि पुण्यराशेः भोगः स्यात् तर्हि विद्यया देवलोकं वा गच्छेत्, कर्मणा पितृलोकं वा गच्छेत्। पुण्यराशेः भोगः स्यात् चेत् तेषां गतिः उक्ता, तदेव स्वर्गलोकः पितृलोकः इत्यादिः गतिः उक्ता तेषां। तत्सत्यम्। इदानीं तादृशं पुण्यराशिरपि नास्ति, पापराशिरपि नास्ति। पापराशिस्तु अस्ति, अत एव तादृशः तृतीयः पन्थः। केवलं पापराशि अस्ति इत्यपि वक्तुं न शक्यते खलु। केवलपापराशिना यामि यातनाः इत्युक्तं खलु। पापराशि येषामस्ति तेषां तत्र भवति भोगः। इदानीं यत्र कः भवति सः? यस्य पापादिक्यं चेत् यामिः यातना, पुण्यादिक्यं चेत् चन्द्रलोको वा अन्यः कश्चन लोको वा, पितृलोको वा देवलोको वा। तर्हि अन्यः कः अवशिष्टः? अथवा एवं वा वक्तुं शक्यते, नरकं गत्वा यातनाः अनुभूय प्रत्यावर्तते। तत् सर्वेषामपि अस्ति। पुण्यलोकं गत्वा चन्द्रलोकं गत्वा अपि पुनः निवर्तते। तदैव तत्रैव यदि पापराशिः तथा अधिका नास्ति तर्हि शीघ्रं प्रत्यावर्तते इति। पुण्यपापराशिः शीघ्रं प्रत्यावर्तते। तत्रैव जायस्व म्रियस्व इत्येतत् तृतीयः पन्थाः इति। तर्हि लोकान्तरगमनम् अस्ति एव। स्वीकर्तव्यं। केषाञ्चिदस्ति, केषाञ्चित् नास्ति। तदेव केषां नास्ति इति वक्तुं शक्यते। येषां तावती पुण्यराशिः पापराशिः नास्ति। नाम किञ्चित् अस्ति चेत् गन्तव्यमेव खलु। यदि तस्य भोगः, तस्य राशिः, इदानीं काचिदेव पुण्यराशिः अस्ति, तस्याः भोगः यदि अग्रिमजन्मनि अत्रैव भूलोके एव विहितः भगवतः, न अत्र कथं समाधानं दातुं शक्यते इत्युक्ते अधिका पुण्यराशिश्चेत् सा अधिककालं चन्द्रलोके तिष्ठति, अधिका पापराशि चेत् अधिककालं नरकं तिष्ठति। समानमस्ति, पुण्यमपि तावदेव पापमपि तावदेव। तदानीं किञ्चित् किञ्चित् भुक्त्वा शीघ्रं भूलोके आगच्छति इति जायस्व म्रियस्व इत्यस्य। लोकगमनं नास्ति इति प्रतिभाति। विना लोकगमनम् इत्युक्ते कुत्रापि तथा नास्ति। साक्षात् भूलोके एव, भूलोके शरीरं परित्यज्य साक्षात् भूलोके शरीरप्राप्तिः इति। यदा जीवः स्थूलशरीरं त्यजति तदानीं गच्छति इन्द्रदेवः तं पुनः साक्षात् प्रत्यावर्तते। तत् कुत्र अस्ति? यदि अस्य इह जन्मनि यद् भोक्तव्यं तत् न परिसमाप्तम्, इह जन्मनि यद् भोक्तव्यं तद् अवशिष्टं, तर्हि सः ततः साक्षात् प्रतिनिवर्तयति। काष्ठादपि उत्थाय आगच्छति इति अस्ति।
यदि एतद् जन्म न परिसमाप्तं तदानीं किं भवति? तादृशानां किं भवति इत्युक्ते गतजन्मनः स्मरणमपि भवति इति अस्ति। केचन अहं यमलोकं गत्वा आगतः इत्यपि वक्तारः सन्ति। तथा एतज्जन्मनः परिसमाप्त्युत्तरं लोकान्तरगमनं भवेदेव खलु। अधिका चर्चा तत्र करणीया। सर्वं विलिख्य स्थापयतु, न विस्मर्तव्यं। योगिनी सर्वं नोट् कृत्वा स्थापयतु। इति तृतीयः पन्थाः कश्चन उपदिश्यते एतेषाम्। अतः तादृशी वा गतिः एतेषां भवति इति। तत्र पुनः प्रश्नः भवति, यदि भवद्भिः उच्यमानमस्ति न तेषां चन्द्रमो गमनमिति, तर्हि इदं कथमुपपद्यते? चन्द्रमसं यदि न गच्छति तर्हि तस्य पुनर्जन्म एव न भवति। कुतः इति चेत् तत्र पञ्चाग्निविद्यायां किञ्चित् उपदिष्टम्। पुरुषस्य योषिदग्नौ यदा आहुतिः दीयते रेतसः, ततः परं मनुष्यजन्म प्राप्नोति इति। ततः परं यदा मरणं भवति सः चन्द्रमसं गच्छन्ति। चन्द्रमसः इदं सर्वं मेघो भूत्वा अभ्रं भवति, अभ्रं भूत्वा प्रवर्षति इत्यादि श्रुत्या तस्य प्रत्यावर्तनं श्रूयते। तथा च चन्द्रमागमनं पूर्वम् अपेक्षते। यदि कस्यचित् पुनर्जन्म उच्यते चेत् तर्हि कथमत्र यदि पुनर्जन्मैव नास्ति, चन्द्रमोगमनमेव नास्ति, तर्हि पुनर्जन्म अस्ति इति कथम् उच्यते इति प्रश्नः। तत्र समाधानत्रयं दत्तं। प्रथमं समाधानं, पापिनां चन्द्रमोगमनं नास्ति, तेषां चन्द्रमोगमनं विनैव प्रत्यावर्तनम्। अयं यः क्रमः उक्तः, पञ्चाग्निषु आहुतिं दत्वा कश्चन जन्म प्राप्नोति, ततः म्रियते, ततः गत्वा ततः चन्द्रमसं गच्छति, ततः मेघो भूत्वा अभ्रं भवति, अभ्रं भूत्वा प्रवर्षति इत्यादिः यः क्रमः उक्तः पुण्यवतामेव, न तु पापिनाम्। अतः पापिभिः तादृशं चन्द्रमोगमनं नापेक्षते पुनर्जन्मनः। द्वितीयं समाधानमित्थं दत्तम्। अयं क्रमः केवलं मनुष्यशरीरप्राप्त्यर्थम् उक्तः, न तु पुरुषः तत्र अस्याः आहुतेः गर्भः सम्भवति इति तत्र श्रुतिः। सः गर्भः तेन गर्भेण पुरुषः उच्यते, मनुष्यत्वजातीयः उच्यते, न तु प्राणिमात्रः। इदानीम् अत्रैव प्रश्नः, पशुषु यः जीवः अस्ति तस्य तु इदानीं चन्द्रलोकादिगमनं नास्ति खलु, तस्य तु भूलोकादेव अग्रिमशरीरप्राप्तिः भूलोके एव किल, इत्युक्ते तस्य लोकान्तरगमनं मनुष्याणामेव तदानीं तदेव उच्यते, तेषां नास्ति गणना। स एव तृतीयः पन्थाः इत्यनेन स्वीकर्तुं शक्यते। ईदृशानां सः स्वीकर्तुं शक्यते इति द्वितीयं समाधानं। प्रथमं समाधानं तत्र इदम् उक्तं, पापिनां पुनर्जन्मनः इदं नापेक्षते, चन्द्रमोगमनं नापेक्षते इति। द्वितीयं समाधानम् उच्यते, अयं क्रमः चन्द्रमसं गत्वा पुनः प्रत्यावर्तनम् इति केवलं मनुष्यशरीरधारिणां कृते, न तु प्राणिमात्राणां। तृतीयं समाधानम् उच्यते, पञ्चम्याम् आहुतौ आपः पुरुषवचसो भवन्ति इति श्रुतिमाधारीकृत्य इदं सर्वम् उक्तं। पञ्चमी आहुतिः या दीयते, रेतसः आहुतिः, तया आपः याः आपः सन्ति तासां पुरुषवचस्त्वमस्ति, पुरुषसंज्ञाभातृत्वमस्ति इति उच्यमानमस्ति। इदानीं पञ्चम्याम् आहुतौ आपः पुरुषवचसो भवन्ति इति यदा उच्यते, तदानीं तस्य अर्थः पञ्चम्याम् आहुतौ सत्याम् अपां पुरुषवचस्त्वमस्ति इति मात्रं, न तु अपञ्चम्याम् आहुतौ पुरुषवचस्त्वं तेषां निराक्रियते अनया श्रुत्या। अतः पञ्चमी आहुतिर्नास्ति चेदपि पुरुषवचस्त्वं भवितुम् अर्हत्येव इति परमं समाधानं दत्तम्।
पञ्चमी आहूतिः यद्यपि न दत्ता केनचित्, नाम यद्यपि देवैः न दत्ता, तथापि तत्र पुरुषवचस्त्वं भवितुम् अर्हति तेषामपाम्। अतः पञ्चम्याम् आहुतौ आपः पुरुषवचसो भवन्ति इत्यस्य अपञ्चम्याम् आहुतौ अपां पुरुषवचस्त्वं न निराक्रियते अनया श्रुत्या व्यर्थता दोषः इति तृतीयं समाधानं दीयते। तत्र किं प्रमाणम् इति चेत् द्रौपदी धृष्टद्युम्न सीता द्रोणादीनाम् अयोनिजत्वं श्रूयते। यद्यपि पुरुषवचस्त्वमस्ति अयोनिजत्वमस्ति। पुरुषवचस्त्वं नाम किम्? मनुष्यशरीरधारित्वम् इति यावत् गन्तुं शक्यते। अतः सीतायाः द्रौपद्याः धृष्टद्युम्नस्य च पुरुषाहुतिः योषिदाहुतिः उभयमपि नास्ति, द्रोणस्य योषिदाहुतिः नास्ति, तावतापि तेषां पुरुषवचस्त्वमस्ति इति कृत्वा तत्र यथा अयोनिजत्वम् उच्यमानमस्ति अपञ्चम्याम् आहुतौ अपि पुरुषवचस्त्वं दृश्यते, तथैव अत्रापि भवितुमर्हति, पापिनां विषयेपि कदाचित् भवितुमर्हति। किञ्च ईदृशमेव अयोनिजत्वं क्वचित् स्वेदजादिषु अपि दृश्यते। चतुर्विधाः भूतग्रामाः उच्यन्ते। स्वेदजः, अण्डजः, उद्भिज्जः, योनिजः इति। तत्र स्वेदजां योषिदाहुतिः पुरुषाहुतिः इति नास्ति, अयोनिजत्वं तेषाम्। अतः तत्र यथा प्राणिनामपि प्राणिमात्रस्यापि कदाचित् ईदृश आहुतिं विना अयोनिजत्वं स्मर्यते, तथैव अत्रापि प्रकृते इति कृत्वा अन्ततो गत्वा इदं सिद्धं भवति, यदि इष्टादीनां सम्यक् निर्वर्तनं क्रियते तर्हि चन्द्रमसं गच्छति सः इष्टाधिकारी, अनिष्टाधिकारिणस्तु चन्द्रमसं न गच्छन्ति। अतः यदि मरणोत्तरम् उत्तमा गतिः अपेक्षते तर्हि अवश्यम् इष्टपूर्तादीनि कर्माणि समीचीनतया निर्वर्तनीयानि, अन्यथा कुगतिः लभ्यते इति। इष्टं कर्म यागादिकं, पूर्तं कर्म तडागनिर्माणादिकं, दत्तं कर्म अपि एकं श्रूयते, तन्नाम बर्हिभ्यः बहिः यद्दानं क्रियते, बर्हिषु यद्दानं क्रियते तद् इष्टादौ एव अन्तर्भवति, दत्ते तत् अतिरिक्तं दानं